याचकः नृपः डा लताबेग पूर्वं कश्चन नृपः आसीत्। सः चन्दनपुरं पालयति स्म। तस्य नाम आसीत् कुसमानः इति। असौ बहु दयावान् आसीत्। यः कोऽपि तं यदि किञ्चिदपि याचते तर्हि सः अवश्यमेव तस्मै किमपि यच्छति स्म एव। एकदा सः आखेटाय वनम् अगच्छत्, परं सः वने किञ्चिदपि न लब्धवान्। शनैः शनैः दिनं व्यतीतं। रात्रिः आगता। सः पिपासया व्याकुलः अभवत्। तेन कुत्रापि जलं न प्राप्तम्। अन्ते च सः भूमौ पतितवान्। तदा कश्चन कृषकः तत्र आगतः। अकस्मात् तस्य दृष्टिः राज्ञः उपरि अपतत्। सः तस्य समीपम् अगच्छत्। पतितं नृपं च स्वगृहम् अनयत्। सः पूर्णरात्रौ नृपम् असेवत। तस्मै जलभोजनादिकम् अयच्छत्। अन्यस्मिन् दिने राजा तम् अकथयत्, भवान् मम बहु सेवाम् अकरोत्। अहं भवते किमपि दातुम् इच्छामि इति। तदा कृषकः अकथयत्, मम समीपे सर्वम् अस्ति। यदि किमपि वस्तु आवश्यकं भविष्यति तर्हि अहम् अवश्यम् एव भवतः प्रासादम् आगमिष्यामि इति। एतत् श्रुत्वा राजा ततः प्रासादं प्रति गतवान्। अग्रे कदाचित् राजा यदा कुरान् नामकस्य धर्मग्रन्थस्य पठनं करोति स्म, तस्य हस्तौ उपरि गगनदिशि प्रसारितौ यदा आस्तां तदैव कृषकः तत्र आगच्छत्। सः राजानं चिरकालपर्यन्तं पश्यन् तत्रैव अतिष्ठत्। किञ्चित् कालानन्तरं राजा तम् अपृच्छत्, अपि कुशलं? किमर्थम् आगतम् अस्ति भवता? किमपि साहाय्यम् अपेक्ष्यते? तदा कृषकः अवदत्, प्रभो, भवतः दयया सर्वं कुशलमेव। मम कश्चन सन्देहः, भवान् हस्तौ उन्नीय किं करोति इति। तदा राजा अकथयत्, अहम् ईश्वरम् अल्लाहं सुखं शान्तिं च याचामि स्म। एतत् श्रुत्वा कृषकः अवदत्, वस्तुतः अहं भवन्तं किमपि याचितुम् आगतः, परं भवान् अपि कश्चन याचकः एव। भवान् ईश्वरं याचते, आवयः कोऽपि भेदः नास्ति। भवान् अपि मत्स्यमानः कश्चन याचकः एव। याचकः याचकं न याचेत। अतः अहं सम्प्रति भवन्तं किञ्चिदपि न याचामि। अहम् ईश्वरम् एव प्रार्थयामि इति। एतावत् कथयित्वा सः स्वगृहं प्रति प्रस्थितवान्। राजा च मूकः अभवत्।